अथ श्री गणपत्यथर्वशीर्षम् हरिः ओम। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं तत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमां। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः। सहसा गणेश विद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीलाङ्गूलास्त्रशत्रुञ्जय हनुमतस्तोत्रम् अथ ध्यानम्। श्रीमन्तं हनुमन्तमातररिपो भेदभोभृत्तटभ्राजितम् चाल्पद्वालधिबन्धवैर्निचयम् चामीकराद्रिप्रभम्। अष्टौ रक्तपिशङ्गनेत्रनलिनं भ्रूभङ्गभङ्गस्फुरत् प्रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां। कौपीनं कटिसूत्रमोञ्जजिनयुग देहं विदेहात्मजा प्राणाधीशपदारविन्दनिरतम् स्वान्तः कृतान्तं द्विषाम् ध्यात्वैवं समराङ्गणस्थितमथा
नेयस्वहृतपङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थयेदर्चितम् हनुमन्नञ्जनासूनो महाबलपराक्रमा लोलल्लाङ्गूलपातेन ममारातिन्निपातय मर्कटाधिपमार्तण्डं मण्डलग्रासकारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अक्षक्षपणपिङ्गाक्ष क्षितिजासुक्षयङ्कर लोलल्लाङ्गूलपातेन ममारातिन्निपातय रुद्रावतार संसार दुःखभारापहारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय श्रीरामचरणाम्भोज मधुपायितमानस लोलल्लाङ्गूलपातेन ममारातिन्निपातय वालिकालरदक्लान्तं सुग्रीवोन्मोचनप्रभो लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताविरहवारेश भग्नसीतेशतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्वन लोलल्लाङ्गूलपातेन ममारातिन्निपातय ग्रस्ताशेष जगत्स्वास्थ्यं राक्षसाम्भोधिमन्दरं लोलल्लाङ्गूलपातेन ममारातिन्निपातय पुच्छगुच्छस्फुरद्वीरं जगद्जग्दारिपत्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जगन्मनोदुर्लङ्घ्य पारावारविलङ्घनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय स्मृतमात्रसमस्तस्तेष्टपूरकप्रणतप्रियं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रात्रिञ्चरचमोराशिं करतनैकविकर्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जानकी जानकी जानी प्रेमपात्र परन्तप लोलल्लाङ्गूलपातेन ममारातिन्निपातय भीमादिकमहावीर वीरावेशावतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वैदेही विरहाक्रान्तं रामरोषैकविग्रहं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वज्राङ्गनखदष्ट्रेश वज्रिवज्रावगुण्ठनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अखर्वगर्वगन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममारातिन्निपातय लक्ष्मणप्राणसन्त्राण त्राततीक्ष्णकरान्वयं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रामादिविप्रयोगार्थं भरताद्यार्तिनाशनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय द्रोणाचलसमुत्क्षेपं समुत्क्षिप्तारिवैभवं लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताशीर्वादसम्पन्ना समस्तावयवाक्षत लोललाङ्गूलपातेन ममारातिन्निपातय इत्येवमश्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठेस्त्वयं यः
स शीघ्रमेवास्तसमस्तशत्रुः प्रमोदते मारुतजप्रसादात्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमां गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सहसा गणेश विद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीलाङ्गूलास्त्रशत्रुञ्जय हनुमतस्तोत्रम् अथ ध्यानम्। श्रीमन्तं हनुमन्तमातररिपो भेदभोभृत्तटभ्राजितं चाल्पद्वालधिबन्धवैर्निचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिशङ्गनेत्रनलिनं भ्रूभङ्गभङ्गस्फुरत् प्रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमोञ्जजिनयुग देहं विदेहात्मजा प्राणाधीशपदारविन्दनिरतं स्वान्तः कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथा
नेयस्वहृतपङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थयेदर्चितम् हनुमन्नञ्जनासूनो महाबलपराक्रमा लोलल्लाङ्गूलपातेन ममारातिन्निपातय मर्कटाधिपमार्तण्डं मण्डलग्रासकारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अक्षक्षपणपिङ्गाक्ष क्षितिजासुक्षयङ्कर लोलल्लाङ्गूलपातेन ममारातिन्निपातय रुद्रावतार संसार दुःखभारापहारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय श्रीरामचरणाम्भोज मधुपायितमानस लोलल्लाङ्गूलपातेन ममारातिन्निपातय वालिकालरदक्लान्तं सुग्रीवोन्मोचनप्रभो लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताविरहवारेश भग्नसीतेशतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्वन लोलल्लाङ्गूलपातेन ममारातिन्निपातय ग्रस्ताशेष जगत्स्वास्थ्यं राक्षसाम्भोधिमन्दरं लोलल्लाङ्गूलपातेन ममारातिन्निपातय पुच्छगुच्छस्फुरद्वीरं जगद्जग्दारिपत्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जगन्मनोदुर्लङ्घ्यं पारावारविलङ्घनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय स्मृतमात्रसमस्तस्तेष्टपूरकप्रणतप्रियं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रात्रिञ्चरचमोराशिं करतनैकविकर्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जानकी जानकी जानी प्रेमपात्र परन्तप लोलल्लाङ्गूलपातेन ममारातिन्निपातय भीमादिकमहावीर वीरावेशावतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वैदेही विरहाक्रान्तं रामरोषैकविग्रहं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वज्राङ्गनखदष्ट्रेश वज्रिवज्रावगुण्ठनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अखर्वगर्वगन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममारातिन्निपातय लक्ष्मणप्राणसन्त्राण त्राततीक्ष्णकरान्वयं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रामादिविप्रयोगार्थं भरताद्यार्तिनाशनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय द्रोणाचलसमुत्क्षेपं समुत्क्षिप्तारिवैभवं लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताशीर्वादसम्पन्न समस्तावयवाक्षत लोललाङ्गूलपातेन ममारातिन्निपातय इत्येवमश्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठेस्त्वयं यः
स शीघ्रमेवास्तसमस्तशत्रुः प्रमोदते मारुतजप्रसादात्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मां गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सहसा गणेश विद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीलाङ्गूलास्त्रशत्रुञ्जय हनुमतस्तोत्रम् अथ ध्यानम्। श्रीमन्तं हनुमन्तमातररिपो भेदभोभृत्तटभ्राजितं चाल्पद्वालधिबन्धवैर्निचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिशङ्गनेत्रनलिनं भ्रूभङ्गभङ्गस्फुरत् प्रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमोञ्जजिनयुग देहं विदेहात्मजा प्राणाधीशपदारविन्दनिरतं स्वान्तः कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथा
नेयस्वहृतपङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थयेदर्चितम् हनुमन्नञ्जनासूनो महाबलपराक्रमा लोलल्लाङ्गूलपातेन ममारातिन्निपातय मर्कटाधिपमार्तण्डं मण्डलग्रासकारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अक्षक्षपणपिङ्गाक्ष क्षितिजासुक्षयङ्कर लोलल्लाङ्गूलपातेन ममारातिन्निपातय रुद्रावतार संसार दुःखभारापहारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय श्रीरामचरणाम्भोज मधुपायितमानस लोलल्लाङ्गूलपातेन ममारातिन्निपातय वालिकालरदक्लान्तं सुग्रीवोन्मोचनप्रभो लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताविरहवारेश भग्नसीतेशतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्वन लोलल्लाङ्गूलपातेन ममारातिन्निपातय ग्रस्ताशेष जगत्स्वास्थ्यं राक्षसाम्भोधिमन्दरं लोलल्लाङ्गूलपातेन ममारातिन्निपातय पुच्छगुच्छस्फुरद्वीरं जगद्जग्दारिपत्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जगन्मनोदुर्लङ्घ्यं पारावारविलङ्घनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय स्मृतमात्रसमस्तस्तेष्टपूरकप्रणतप्रियं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रात्रिञ्चरचमोराशिं कर्तनैकविकर्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जानकी जानकी जानी प्रेमपात्र परन्तप लोलल्लाङ्गूलपातेन ममारातिन्निपातय भीमादिकमहावीरं वीरावेशावतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वैदेही विरहाक्रान्तं रामरोषैकविग्रहं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वज्राङ्गनखदष्ट्रेश वज्रिवज्रावगुण्ठनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अखर्वगर्वगन्धर्व पर्वतोद्भेदनस्वरं लोलल्लाङ्गूलपातेन ममारातिन्निपातय लक्ष्मणप्राणसन्त्राणं त्राततीक्ष्णकरान्वयं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रामादिविप्रयोगार्थं भरताद्यार्तिनाशनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय द्रोणाचलसमुत्क्षेपं समुत्क्षिप्तारिवैभवं लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताशीर्वादसम्पन्न समस्तावयवाक्षत लोललाङ्गूलपातेन ममारातिन्निपातय इत्येवमश्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठेस्त्वयं यः
स शीघ्रमेवास्तसमस्तशत्रुः प्रमोदते मारुतजप्रसादात्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मां गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता संधिः सहसा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता। ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीलाङ्गूलास्त्रशत्रुञ्जय हनुमतस्तोत्रम् अथ ध्यानम्। श्रीमन्तं हनुमन्तमातररिपो भेदभो भृत्तटभ्राजितम् चाल्पद्वालधिबन्धवैर्निचयम् चामीकराद्रिप्रभम् अष्टौ रक्तपिशङ्गनेत्रनलिनं भ्रूभङ्गभङ्गस्फुरत् प्रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमोञ्जजिनयुग देहं विदेहात्मजा प्राणाधीशपदारविन्दनिरतं स्वान्तः कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथा
नेयस्वहृतपङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थयेदर्चितम् हनुमन्नञ्जनासूनो महाबलपराक्रमा लोलल्लाङ्गूलपातेन ममारातिन्निपातय मर्कटाधिपमार्तण्डं मण्डलग्रासकारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अक्षक्षपणपिङ्गाक्ष क्षितिजासुक्षयङ्कर लोलल्लाङ्गूलपातेन ममारातिन्निपातय रुद्रावतार संसार दुःखभारापहारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय श्रीरामचरणाम्भोज मधुपायितमानस लोलल्लाङ्गूलपातेन ममारातिन्निपातय वालिकालरदक्लान्तं सुग्रीवोन्मोचनप्रभो लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताविरहवारेश भग्नसीतेशतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्वन लोलल्लाङ्गूलपातेन ममारातिन्निपातय ग्रस्ताशेष जगत्स्वास्थ्यं राक्षसाम्भोधिमन्दरं लोलल्लाङ्गूलपातेन ममारातिन्निपातय पुच्छगुच्छस्फुरद्वीरं जगद्जग्दारिपत्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जगन्मनोदुर्लङ्घ्य पारावारविलङ्घनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय स्मृतमात्रसमस्तस्तेष्टपूरकप्रणतप्रियं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रात्रिञ्चरचमोराशिं कर्तनैकविकर्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जानकी जानकी जानी प्रेमपात्र परन्तप लोलल्लाङ्गूलपातेन ममारातिन्निपातय भीमादिकमहावीर वीरावेशावतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वैदेही विरहाक्रान्तं रामरोषैकविग्रहं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वज्राङ्गनखदष्ट्रेश वज्रिवज्रावगुण्ठनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अखर्वगर्वगन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममारातिन्निपातय लक्ष्मणप्राणसन्त्राण त्राततीक्ष्णकरान्वयं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रामादिविप्रयोगार्थं भरताद्यार्तिनाशनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय द्रोणाचलसमुत्क्षेपं समुत्क्षिप्तारिवैभवं लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताशीर्वादसम्पन्ना समस्तावयवाक्षत लोललाङ्गूलपातेन ममारातिन्निपातय इत्येवमश्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठेस्त्वयं यः
सशीघ्रमेवास्तसमस्तशत्रुः प्रमोदते मारुतजप्रसादात्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मां गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता संधिः सहसा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता। ओम गंगणपतये नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमंकुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पैः सुपूजितं भक्तानुकंपिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीलाङ्गूलास्त्रशत्रुञ्जय हनुमतस्तोत्रम् अथ ध्यानम्। श्रीमन्तं हनुमन्तमातररिपो भेदभोभृत्तटभ्राजितं चाल्पद्वालधिबन्धवैर्निचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिशङ्गनेत्रनलिनं भ्रूभङ्गभङ्गस्फुरत् प्रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्रमोञ्जजिनयुग देहं विदेहात्मजा प्राणाधीशपदारविन्दनिरतं स्वान्तः कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथा
नेयस्वहृतपङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थयेदर्चितं हनुमन्नञ्जनासूनो महाबलपराक्रमा लोलल्लाङ्गूलपातेन ममारातिन्निपातय मर्कटाधिपमार्तण्डं मण्डलग्रासकारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अक्षक्षपणपिङ्गाक्ष क्षितिजासुक्षयङ्कर लोलल्लाङ्गूलपातेन ममारातिन्निपातय रुद्रावतार संसार दुःखभारापहारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय श्रीरामचरणाम्भोज मधुपायितमानस लोलल्लाङ्गूलपातेन ममारातिन्निपातय वालिकालरदक्लान्तं सुग्रीवोन्मोचनप्रभो लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताविरहवारेश भग्नसीतेशतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्वन लोलल्लाङ्गूलपातेन ममारातिन्निपातय ग्रस्ताशेष जगत्स्वास्थ्यं राक्षसाम्भोधिमन्दरं लोलल्लाङ्गूलपातेन ममारातिन्निपातय पुच्छगुच्छस्फुरद्वीरं जगद्जग्दारिपत्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जगन्मनोदुर्लङ्घ्य पारावारविलङ्घनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय स्मृतमात्रसमस्तस्तेष्टपूरकप्रणतप्रियं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रात्रिञ्चरचमोराशिं करतनैकविकर्तनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय जानकी जानकी जानी प्रेमपात्र परन्तप लोलल्लाङ्गूलपातेन ममारातिन्निपातय भीमादिकमहावीर वीरावेशावतारकं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वैदेही विरहाक्रान्तं रामरोषैकविग्रहं लोलल्लाङ्गूलपातेन ममारातिन्निपातय वज्राङ्गनखदष्ट्रेष वज्रिवज्रावगुण्ठनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय अखर्वगर्वगन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममारातिन्निपातय लक्ष्मणप्राणसन्त्राण त्राततीक्ष्णकरान्वयं लोलल्लाङ्गूलपातेन ममारातिन्निपातय रामादिविप्रयोगार्थं भरताद्यार्तिनाशनं लोलल्लाङ्गूलपातेन ममारातिन्निपातय द्रोणाचलसमुत्क्षेपं समुत्क्षिप्तारिवैभवं लोलल्लाङ्गूलपातेन ममारातिन्निपातय सीताशीर्वादसम्पन्ना समस्तावयवाक्षता लोललाङ्गूलपातेन ममारातिन्निपातय इत्येवमश्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठेस्त्वयं यः
સશીઘ્રમેવાસ્તસમસ્તશત્રુઃ પ્રમોદતે મારુતજ પ્રસાદાત.